श्री ऋषिमंडल महास्तोत्र। आद्यन्ताक्षर संलक्ष्य मक्षरं व्याप्य स्थितम् अग्निज्वालासमं नाद बिन्दुरेखासमन्वितम् अग्निज्वालासमाक्रान्तं मनोमलविशोधकं देदीप्यमानहृत्पद्मे तत्पदं नौमि निर्मलम्। अर्हमित्यक्षरं ब्रह्म वाचकं परमेष्ठिन सिद्धचक्रादिमं बीजं सर्वतः प्रणिदद्महे। ॐ नमो रत्भ्य ईशेभ्य ॐ सिद्धेभ्यो नमो नमः। ॐ नमः सर्वसूरेभ्य उपाध्यायेभ्य ॐ नमः। ॐ नमः सर्वसाधुभ्य ॐ ज्ञानेभ्यो नमो नमः। ॐ नमस्तत्त्वदृष्टिभ्य चारित्रेभ्यस्तु ॐ नमः। श्रेयसेस्तु श्रियस्त्वेत दर्हदाध्यष्टकं शुभं स्थानेष्वष्टसुविन्यस्तं पृथग्बीजसमन्वितम्। आद्यपदं शिखां रक्षेत् परं रक्षेत्तु मस्तकं तृतीयं रक्षेन्नेत्रे द्वे तूर्यं रक्षेच्च नासिकं पञ्चमं तु मुखं रक्षेत् षष्ठं रक्षेच्च घण्टिकां सप्तं रक्षेन्नाभ्यन्तं रक्षेत्पादान्तमाष्टमम्। ॐ रां ह्रीं रुं रुं ह्रीं रैं रौं रः। ॐ अस्याउसा ज्ञानदर्शनचारित्रेभ्यो ह्रीं नमः। पूर्वं प्रणवतः शान्त सरेफो द्वितिपञ्चशान् सप्ताष्टदश सूर्याङ्कान् श्रीतो बिन्दुस्वरान् पृथक् पूज्यनामाक्षरा आद्या पञ्चैते ज्ञानदर्शने चारित्रेभ्यो नमो मध्ये ह्रीं शान्तसमलं कृत जम्बुवृक्षधरो द्वीप क्षारोदधि समावृत अर्हदाध्यष्टकैरष्ट काष्ठाधिष्ठैरलङ्कृतः तन्मध्ये सङ्गतो मेरु कुटलक्षैरलङ्कृत उच्चैरुच्चैस्तरस्तार तारामण्डलमण्डित तस्योपरि सकारन्त बीजमध्यस सर्वगं नमामि बिम्बमारन्तं ललाटस्थं निरञ्जनम्। अक्षयं निर्मलं शान्तं बहुलं जाडयतोचितं निरीहं निरहङ्कारं सारं सारतरं धनम्। अनुद्वतं शुभं स्वीतं सात्विकं राजसम्मतं तामसं क्षीरसम्बुद्धं तैजसं सर्वरीसमं साकारं च निराकारं सरसं वीरसं परं परापरं परातीतं परं परपरापरम्। एकवर्णं द्विवर्णं च त्रिवर्णं तूर्यवर्णकं पञ्चवर्णं महावर्णं सपरं च परापरं सकलं निष्कलं तुष्टं निवृतं भान्तिवर्जितं निरञ्जनं निराकारं निर्लेपं वीतसंशयम्। ईश्वरं ब्रह्म सम्बुद्धं शुद्धं सिद्धं मतं गुरुं ज्योतिरूपं महादेवं लोकालोकप्रकाशकम्। अर्हदाख्यस्तु वर्णान्तः सरेफो बिन्दुमण्डित तूर्यस्वरसमायुक्तो बहुदानादमालित। अस्मिन् बीजे स्थिता सर्वे वृषभाद्याजिनेश्वरा वर्णैर्निजैर्निजैर्युक्ता ध्यातव्यास्तत्र सङ्गता। नादश्चन्द्रसमाकारो बिन्दुर्नीलसमप्रभ कलारुणसमासान्त स्वर्णाभः सर्वतोमुख शिरः सल्लीन ईकारो विनीलो वर्णतः स्मृत वर्णानुस्वारसंलीनं तीर्थकृन्मण्डलं स्तुम। चन्द्रप्रभपुष्पदन्तौ नादस्थितिश्रमाश्रितौ बिन्दुमध्यगतौ नेमि सुव्रतौ जिनसत्तमौ पद्मप्रभवासुपूज्यौ कलापदमधिष्ठितौ शिरस्थितिसल्लीनौ। पार्श्वमल्लीजिनोत्तमौ। ऋषभं चाजितं वन्दे सम्भवं चाभिनन्दनं श्रीसुमतिं सुपार्श्वं च वन्दे श्रीशीतलं जिनं। श्रेयांसं विमलं वन्दे नन्तं श्रीधर्मनाथकं शान्तिं कुन्थुमरारन्तं नमिं वीर नमाम्यहं। षोडशैवं जिनानेतान् गाङ्गेयद्युतिसन्निभान् त्रिकालं नौमि सद्भक्त्या हराक्षरमधिष्ठितान्। शेषास्तीर्थकृतः सर्वे हरस्थाने नियोजिता मायाबीजाक्षरं प्राप्ताश्चतुर्विंशतिरर्हतां। गतरागद्वेषमोहा सर्वपापविवर्जिता सर्वदा सर्वकालेषु ते भवन्तु जिनोत्तमाम्। देवदेवस्य चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मां हिंसन्तु पन्नगा। देवदेवस्य चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मां हिंसन्तु पक्षिणा। देवदेवस्य चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मां हिंसन्तु शूकरा। देवदेवस्य चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मां हिंसन्तु सिंहका। देवदेवस्य चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मां हिंसन्तु शृङ्गिणा। देवदेवस्य चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मां हिंसन्तु गोनसा। देवदेवस्य चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मां हिंसन्तु नृंष्टिना। देवदेवस्य चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मां हिंसन्तु वृश्चिका। देवदेवस्य चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मां हिंसन्तु चित्रका। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मां हिंसन्तु हस्तिना। देवदेवस्य चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मां हिंसन्तु रेपला। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मां हिंसन्तु दानवा। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मां हिंसन्तु केचरा। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मां हिंसन्तु देवता। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मां हिंसन्तु राक्षसा। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मां हिंसन्तु मुद्गला। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मां हिंसन्तु कुग्रहा। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मां हिंसन्तु व्यन्तरा। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मां हिंसन्तु तस्करा। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मां हिंसन्तु ग्रामीणा। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मां हिंसन्तु भूमिपा। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मां हिंसन्तु दुर्जना। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मां हिंसन्तु पाप्मनम्। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मां हिंसन्तु व्याधय। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मां हिंसन्तु हिंसका। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मा मां हिंसन्तु शत्रव। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मा मां हिंसन्तु वह्नय। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मा मां हिंसन्तु जुम्बिका। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मा मां हिंसन्तु तो यदा। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मा मां हिनस्तु डाकिनी। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मा मां हिनस्तु याकिनी। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मा मां हिनस्तु राकिनी। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मा मां हिनस्तु लाकिनी। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मा मां हिनस्तु काकिनी। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मा मां हिनस्तु शाकिनी। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मा मां हिनस्तु हाकिनी। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मा मां हिनस्तु जाकिनी। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मा मां हिनस्तु नागिनी। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मा मां हिनस्तु जृम्भिणी। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मा मां हिनस्तु व्यन्तरी। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मा मां हिनस्तु मानवी। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मा मां हिनस्तु किन्नरी। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मा मां हिनस्तु दैवं हि। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मा मां हिनस्तु योगिनी। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं मा मां हिनस्तु भाकिनी। देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादीत सर्वाङ्गं सा मां पातु सदैव हि। श्रीगौतमस्य या मुद्रा तस्या या भुवि लब्धय ताभिरभ्यधिकज्योतिरर्हन् सर्वनिधीश्वर। पातालवासिनो देवा देवा भूपीठवासिना स्वर्वासिनोऽपि ये देवा सर्वे रक्षन्तु मामित। ये वधिलब्धयो ये तु परमावधिलब्धय ते सर्वे मुनयो दिव्या मां संरक्षन्तु सर्वत। ॐ भवनेन्द्र व्यन्तरेन्द्र ज्योतिष्केन्द्र कल्पेन्द्रेभ्यो नमो नमः। श्रुतावधि देशावधि सर्वावधि परमावधि बुद्धिरुद्धि प्राप्त सर्वौषधि प्राप्त नन्त बलर्धि प्राप्त तत्त्वर्धि प्राप्त रसर्धि प्राप्त वैक्रियर्धि प्राप्त क्षेत्रर्धि प्राप्ता क्षीणमहानसिद्धिर्प्राप्तेभ्यो नमः। दुर्जनाभूतवेताला पिशाचा मुद्गलास्तथा ते सर्वेऽप्युपशाम्यन्तु देवदेवः प्रभावत। ॐ ह्रीं ह्रीं श्रीधुतिर्लक्ष्मी गौरी चण्डी सरस्वती जयम्बा विजया कीलन्ना जिता नित्या मदद्रवा कामङ्गा कामबाणा च सानन्दानन्दमालिनी माया मायाविनी रौद्री कला काली कली प्रिया। एता सर्वा महादेव्यो वर्तन्ते या जगत्। जगत्त्रये मह्यं सर्वाः प्रयच्छन्तु कान्तिं लक्ष्मीं द्रुतिं मतिं। दिव्यो गोप्यः सुदुष्प्राप्य श्रीऋषिमण्डलस्तव भाषितस्तीर्थनाथेन जगत्त्राणकृते नघ। रणे राजकुले वह्नौ जले दुर्गे गजे हरौ श्मशाने विपिने घोरे स्मृतो रक्षति मानवं। राज्यभ्रष्टानिजं राज्यं पदभ्रष्टानिजं पदं लक्ष्मीभ्रष्टानिजां लक्ष्मीं प्राप्नुवन्ति न संशय। भार्यार्थी लभते भार्यां सुतार्थी लभते सुतं विद्यार्थी लभते विद्यां नरः स्मरणमात्रतः। स्वर्णे रौप्ये पटे कांस्ये लिखित्वा यस्तु पूज्येत तस्यैवाष्टमहासिद्धिर्गृहे वसति शाश्वती। भुर्जपत्रे लिखित्वेदं गलके मूर्ध्नि वा भुजे धारितं सर्वदा दिव्यं सर्वभीतिविनाशकं। भूतैः प्रेतैर्गृहैर्यक्षैः पिशाचैः मुद्गलैर्मलैः वातपीतकफोद्रैकैर्मुच्यते नात्र संशयः। ॐ भूर्भुवः स्वस्त्रयीपीठ वर्तिनः शाश्वताजिनः तैः स्तुतैर्वन्दितैर्द्रष्टैर्यत्फलं तत्फलं स्मृतौ। एतद्गोप्यं महास्तोत्रं न देयं नस्य कस्यचित् मिथ्यात्ववासिने दत्ते बालहत्या पदे पदे। आचाम्लादि तपः कृत्वा पूजयित्वा जिनावलिम् अष्टसाहस्रिको जापः कार्यस्तत्सिद्धिहेतवे। शतमष्टोत्तरं प्रातर्ये पठन्ति दिने दिने तेषां न व्याधयो देहे प्रभवन्ति च सम्पद। अष्टमासावधिं यावत् प्रातरुत्थाय यः पठेत् स्तोत्रमेतन्महातेज स्त्वर्हद्बिम्बः स पश्यति। दृष्टे सत्यार्थे बिम्बे भवे सप्तमके ध्रुवं पदं प्राप्नोति शुद्धात्मा परमानन्दनन्दित। विश्ववन्द्यो भवेद्याता कल्याणानि च सोऽश्नुते गत्वा स्थानं परं सोऽपि भूयस्तु न निवर्तते। इदं स्तोत्रं महास्तोत्रं स्तुतीनामुत्तमं पदं पठनात् स्मरणात् लभते पदमव्ययम्। ऋषिमण्डलनामैतत् पुण्यपापप्रणाशकं दिव्यतेजो महास्तोत्रं स्मरणात् पठनात् शुभं। विघ्नोगः प्रलयं यान्ति आपदौ नैव कर्हचित् हृदय समृद्धय सर्वा स्तोत्रस्यास्य प्रभावत। श्रीवर्धमानशिष्येण गणभृद्गौतमर्षिणा ऋषिमण्डलनामैतत् भाषितं स्तोत्रमुत्तमम्।